श्रीहरे नमः। श्रीपराशरभट्टार्यः श्रीरङ्गेशपुरोहितः श्रीवत्साङ्कसुतः श्रीमान् श्रेयसे मेस्तु भूयसे। श्रियै समस्तचिदचिद्विधानव्यसनं हरेः अङ्गीकारिभिरालोकैः सार्थयन्त्यै कृतोऽञ्जलिः। उल्लासपल्लवितपालितसप्तलोकी निर्वाहकोरकितनेमकटाक्षलीलां श्रीरङ्गहर्म्यतलमङ्गलदीपरेखां श्रीरङ्गराजमहिषीं श्रियमाश्रयामः। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भत् प्रतिदिशभुजशाखश्रीसकानोकहर्दिः स्तननयनगुलुच्चस्पारपुष्पद्भिरेपा रचयतु मयि लक्ष्मीकल्पवल्लीकटाक्षान्। यद्भ्रूभङ्गाप्रमाणं स्थिरचररचना तारतम्ये मुरारेः वेदान्तास्तत्त्वचिन्तां मुरभिदुरसि यत्पादचिह्नैस्तरन्ति भोगोपोद्घातकेली चुलकितभगवद्वैश्वरूप्यानुभावा सा नः श्रीरास्तृणीताम् अमृतलहरिधीलङ्घनीयैरपाङ्गैः। यद्यावत्तव वैभवं तदुचितस्तोत्राय दूरे स्पृहा स्तोतुं के वयमित्यदश्च जगृहुः प्राञ्चो विरिञ्चादयः। अप्येवं तव देवि वाङ्मनसयोर्भाषानभिज्ञं पदं का वाच प्रयतामहे कवयितुं स्वस्ति प्रशस्त्यै गिराम्। स्तोतारं तमुशन्ति देवि कवयो यो विस्तृणीते गुणान् स्तोतव्यस्य ततश्च ते स्तुतिधुरा मय्येव विश्राम्यति। यस्मादस्मदमर्शनीयफणिति स्वीकारतस्ते गुणाः क्षान्त्यौदार्यदयादयो भगवति स्वां प्रस्नुवीरन् प्रथाम्। सूक्तिं समग्रयतु न स्वयमेव लक्ष्मीः श्रीरङ्गराजमहिषी मधुरैकटाक्षैः वैदग्ध्यवर्णगुणगुम्भनगौरवैर्यां कण्डूलकर्णकुहराः कवयोधयन्ति। अनाघ्रातावद्यं बहुगुणपरीणाहि मनसो दुहानं सौहार्दं परिचितमिवाथापि गहनं पदानां सौभ्रात्रात् अनिमिषनिषेव्यं श्रवणयोः त्वमेव श्रीर्मह्यं बहुमुखयवाणी विलसितं। श्रियश्रीः श्रीरङ्गेशय तव च हृद्यां भगवतीं श्रियं त्वत्तोऽप्युच्चैर्वयमिह फणामः शृणुतरां दृशौ ते भूयास्तां सुखतरलतारे श्रवणतः पुनर्हर्षोत्कर्षात् स्फुटतु भुजयोः कञ्चुकशतम्। देवि श्रुतिं भगवतीं प्रथमे पुमांसः त्वत्सद्गुणौघमणिकोशगृहं गृह्णन्ति तद्वारपाटनपटूनि च सेतिहासः सन्तर्कणस्मृतिपुराणपुरःसराणि आहुर्वेदानमानं कतिचन कतिचाराजकं विश्वमेतत् राजन्वत्केचिदीशं गुणिनमपि गुणैस्तं दरिद्राणमन्ये भिक्षावन्ये सुराजं भवमिति च जडास्ते तलातल्यकार्षुः एते श्रीरङ्गहर्म्याङ्गणकनकलते न क्षणं लक्ष्यमासन् मनसि विलसताक्ष्णा भक्तिसिद्धाञ्जनेन श्रुतिशिरसि निगूढं लक्ष्मीते वीक्षमाणाः
निधिमिव महिमानं भुञ्जते येऽपि धन्याः ननु भगवति दैवीं सम्पदं ते विजाताः अस्येषाना जगत इति ते धीमहि यां समृद्धिं श्रीसूक्तं बहुमुखयते तां च शाखानुशाखम् ईष्टे कश्चिज्जगत इति यः पौरुषे सूक्त उक्तः तं च त्वत्कम्पतिमधिजगा उत्तरश्चानुवाकः उद्बाहुस्त्वाम् उपनिषदसावाहनैका नियन्त्री श्रीमद् रामायणमपि परं प्राणिति त्वच्चरित्रे स्मर्तारोस्मज्जननियतमेसेतिहासैः पुराणैः निन्युर्वेदान् अपि च ततमे त्वन्महिम्नि प्रमाणम् आकुग्रामनियामकादपि विभोरासर्वनिर्वाहकात् ऐश्वर्यं यदि होत्तरोत्तरगुणं श्रीरङ्गभर्तुः प्रिये तुङ्गं मङ्गलमुज्ज्वलं गरिमवत्पुण्यं पुनः पावनं धन्यं यत्तददश्च वीक्षणभुवस्ते पञ्चशा विप्रुषः एको मुक्तातपत्रप्रचलमणिघणात्कारिमौळिर्मनुष्यः दृप्यद्दन्तावळस्तो न गणयति न तान्यक्षणं शोणिपालान् यत्तस्मै तिष्ठतेऽन्यकृपणमशरणो दर्शयन् दन्तपङ्क्ति तत्ते श्रीरङ्गराजप्रणयिनि नयनोदञ्चितन्यञ्चिताभ्याम् रतिर्मति सरस्वती धृतिसमृद्धिसिद्धिश्रियः सुधासखियतो मुखं चिचलिषेत्तव भ्रूलता ततो मुखमतेन्दिरे बहुमुखीम् अहं पूर्विकां विगाह्य च वशं वदाः परिवहन्ति कूलङ्कषाः सहस्तिरपरित्रसव्रजविरिञ्चना किञ्चनैः अनोकः बृहस्पतिप्रबलविक्लवप्रक्रियम् इदं सदसदात्मना निखिलमेव निम्नोन्नतम् कटाक्ष तदुपेक्षयोः तव हि लक्ष्मि तत्ताण्डवम् काले शंसति योग्यतां चिदचितोरन्योन्यमालिङ्गतोः भूताहङ्कृतिबुद्धिपञ्चकरणी स्वान्तप्रवृत्तीन्द्रियैः अण्डानावरणैः सहस्रमकरोत् तान् भूर्भुवः स्वर्वतः श्रीरङ्गेश्वर देवि ते विहृतये सङ्कल्पमानः प्रियः शब्दादीन् विषयान् प्रदर्श्य विभवं विस्मार्य दास्यात्मकम् वैष्णव्या गुणमाययात्मनिवहान् विप्लाव्य पूर्वः पुमान् पुंसापण्यवधूविडम्बिवपुषा धूर्ता निवायासयन् श्रीरङ्गेश्वरि कल्पते तव परिहासात्मने केलये यद्दूरे मनसो यदेव तमसः पारे यदत्यद्भुतं यत्कालादपचेलिमं सुरपुरी यद्गच्छतो दुर्गतिः सायुज्यस्य यदेव सूतिरथवा यद्दुर्ग्रहं मद्गिरां तद्विष्णोः परमं पदं तव कृते मातः समां नाशिशुः हेलायामखिलं चराचरमिदं भोगे विभूतिः परा पुण्यास्ते परिचारकर्मणि सदा पश्यन्ति ये सूरयः श्रीरङ्गेश्वर देवि केवलकृपा निर्वाह्य वर्गे वयं शेषित्वे परमः पुमान् परिकरा हेते तव स्मारणे आज्ञानुग्रह भीमकोमलपुरी पालाफलं भेजुषां
या योध्येत्यपराजितेति विदिता नाकम्परेण स्थिता भावैरद्भुतभोगभूमगहनैः सान्द्रासुधास्यन्दिभिः श्रीरङ्गेश्वरगेह्यलक्ष्मीयुवयोः तां राजधानीं विदुः तस्यां च त्वत्कृपावन्निरवधिजनता विश्वमार्हावकाशम् सङ्कीर्णं दास्यतृष्णा कलितपरिकरैः पुंभिरानन्दनिघ्नैः स्नेहादस्तानरक्षाव्यसनिभिरभयं शार्ङ्गचक्रासि मुख्यैः आनन्दैकार्णवं श्रीः भगवति युवयोराहुरास्तानरत्नम् तत्र स्रक्स्पर्शगन्धं स्फुरदुपरिफणारत्नरोचिर्वितानं विस्तीर्यानन्तभोगं तदुपरि नयता विश्वमेकातपत्रम् तैस्तैः कान्तेन शान्तोदितगुणविभवैः अर्हता त्वाम् असङ्ख्यैः अन्योन्याद्वैतनिष्ठा गणरसगहनान् देवि बध्नासि भोगान् भोग्या वामपि नान्तरीयकतया पुष्पाङ्गरागैः समम् निर्वृत्तप्रणयातिवाहनविधौ नीतापरिवाहताम् देवि त्वामनुनीलया सह महीदेव्यः सहस्रं तथा याभिस्त्वं स्तनबाहुदृष्टिभिरिव स्वाभिः प्रियं श्लाघसे ते साध्या सन्ति देवा जननि गुणवपुर्वेशवृत्तस्वरूपैः भोगैर्वा निर्विशेषा सवयस इव ये नित्यनिर्दोषगन्धाः हे श्रीः श्रीरङ्गभर्तुस्तव च पदपरीचारवृत्यै सदापि प्रेमप्रद्राणभावा विलहृदयहठात्कारकैङ्कर्यभोगाः स्वरूपं स्वातन्त्र्यं भगवत इदं चन्द्रवदने त्वदाश्लेषोत्कर्षाद् भवति खलु निष्कर्षसमये त्वमासीर्मातश्रीः कमितुरिदमित्थं त्वविभवः तदन्तर्भावात् त्वां न पृथगभिधत्ते श्रुतिरपि तव स्पर्शादीशं स्पृशति कमले मङ्गलपदं तवेदं नोपाधेरुपनिपतितं श्रीरसियतः प्रसूनं पुष्यन्तीमपि परिमलर्धिं जिगदिषुः न चैवं त्वादेवं स्वदत इति कश्चित् कवयते अपाङ्गा भूयांसो यदुपरि परं ब्रह्म तदभूत् अमी यत्र द्वित्रा स च शतमखादिस्तदधरात् अतः श्रीराम्नायस्तदुभयमुषं स्वां प्रणिजगौ प्रशस्तिः साराज्ञो यदपि च पुरीकोशकथनम् स्वतः श्रीस्त्वं विष्णो स्वमसि तत एवैष भगवान् त्वदायत्तद्दित्वेऽप्यभवदपरीधेन विभवः स्वया दीप्त्या रत्नं भवदपि महार्घं न विगुणं न कुण्ठस्वातन्त्र्यं भवति च न चान्याहितगुणम् प्रशकनबलज्योतिर्ज्ञानैश्वरी विजयप्रथा प्रणतवर्णप्रेमक्षेमङ्करत्वपुरःसराः अपि परिमलकान्तिर्लावण्यमर्चिरितीन्दिरे तव भगवतश्चैते साधारणा गुणराशयः अन्येऽपि यौवनमुखा युवयोः समानाः श्रीरङ्गमङ्गलविजृम्भणवैजयन्ती तस्मिंस्तव त्वयि च तस्य परस्परेण विस्तीर्य दर्पण इव प्रचुरं स्वदन्ते युवत्वादौ तुल्येऽप्यपरवशता शत्रुशमन स्थिरत्वादीन् कृत्वा भगवति गुणान् पुंस्त्वसुलभान्
त्वयि स्त्रीत्वैकान्तान् मृदिमपतिपारार्त्यकरुणा क्षमादीन् वा भोक्तुं भवति युवयोरात्मनिविदा घनकनकद्युतियुवदशामपि मुग्धदशां युवतरुणत्वयोरुचितमाभरणादिपरं ध्रुवमसमानदेशविनिवेशि विभज्य हरौ त्वयि च कुशेशयोदरविहारिणि निर्विशसि अङ्गं ते मृदुशीतमुग्धमधुरोदारैर्गुणैर्गुम्भतः क्षीराब्धे किमृजीशताम् उपगता मन्ये महार्घास्ततः इन्दुकल्पलता सुधा मधुमुखा इत्याविलां वर्णनां श्रीरङ्गेश्वरि शान्तकृत्रिमखतं दिव्यं वपुर्नार्हति प्रणमदनुविदित्सा वासनानम्रमग्रे प्रणयि परिचिचीषा कुञ्चितं पार्श्वकेन कनकनिकषचञ्चम्पकस्रक्समान प्रवरमिदमुदारं वश्मवाचामभूमिः एकं न्यञ्चनतीक्षमं मम परं चाकुञ्चपादाम्बुजम् मध्ये विष्टरपुण्डरीकमभयं विन्यस्य हस्ताम्बुजं त्वां पश्येम निषेदुषीं प्रतिकनं कारुण्यकूलङ्कषस्पारापाङ्गतरङ्गमम्बमधुरं मुग्धं मुखं बिभ्रतीं सुरभितनिगमान्तं वन्दिशीयेन्दिरायाः तव कमलपलाशप्रक्रियं पादयुग्मं वहति यदुपमर्दैर्वैजयन्ती हिमाम्बः प्लुतिभिरिव नवत्वं कान्तवाहान्तराले त्वत्स्वीकारकलावलेपकलुषा राज्ञां दृशो दुर्वचाः नित्यं त्वन्मधुपानमत्तमधुप श्रीनिर्भराभ्यां पतिं दृग्भ्यामेव हि पुण्डरीकनयनं वेदो विदामासते साक्षाल्लक्ष्मि तवावलोकविभव काक्वाकया वर्ण्यते आनन्दात्मभिरीशमज्जनमदक्षीबालसैरागल प्रेमार्द्रैरपि कूलमुद्वह कृपा सम्प्लावितास्मादृशैः पद्मे ते प्रतिबिन्दुबद्धकनिकब्रह्मादिविष्कम्भकैः ऐश्वर्योद्गमगद्गदैरशरणं मां पालयालोकितैः पादारुन्तुदमेव पङ्कजरजश्चेटीभृशालोकितैः अङ्गं म्लानिरथाम्बसाहसविधौ लीलारविन्दग्रहः डोलाते वनमालया हरिभुजे हा कष्टशब्दास्पदम् केन श्रीरतिकोमला तनुरियं वाचां विमर्दक्षमा आमर्यादमकण्टकं स्तनयुगं नाद्यापि नालोकितभ्रूभेदस्मितविभ्रमा जहति वा नैसर्गिकत्वायशः सूते शैशवयौवनव्यतिकरो गात्रेषु ते सौरभं भोगस्रोतसि कान्तदेशिककरग्राहेण गाः क्षमः आमोदाद्भुतशालि यौवनदशा व्याकोचमम्लानिमत् सौन्दर्यामृतसेकशीतलमिदं लावण्यसूत्रार्पितं श्रीरङ्गेश्वरि कोमलाङ्गसुमनः सन्दर्भणं देवि ते कान्तोरप्रतियत्नमर्हति कविं धिङ्मामकाण्डाकुलम् मर्मस्पृशो रससिरा व्यतिविद्यवृत्तैः कान्तोपभोगललितैर्लुलिताङ्गयष्टिः पुष्पावलीवरसिकभ्रमरोपभुक्ता त्वं देवि नित्यमभिनन्दयसे मुकुन्दम्
कनकरशना मुक्ता ताटङ्कहारललाटिका मणिसुरतुला कोटिप्रायैर्जनार्दनजीविके प्रकृतिमधुरं गात्रं जागर्तिमुग्धविभूषणैः वलयशकलैर्दुग्धं पुष्पैश्च कल्पलता यथा सामान्यभोग्यमपि कौस्तुभवैजयन्ती पञ्चायुधादिरमणः स्वयमेव बिभ्रत् तद्भारकेदमिव ते परिहर्तु कामः श्रीरङ्गधाम मणिमञ्जरिगाहते त्वाम् यदि मनुजतिरश्चां लीलया तुल्यवृत्तेः अनुजनुरनुरूपा देवी नावातरिष्यः असरसमभविष्यन्नर्मनाथस्य मातः दरदलदरविन्दोदन्तकान्तायताक्षी स्खलितकटकमाल्यैर्दोर्भिरब्धिं मुरारेः भगवति दधिमातं मत्नतः श्रान्तिशान्त्यै भ्रमदमृततरङ्गा वर्तत प्रादुरासीः स्मितनयनसुधाभिः सिञ्चति चन्द्रिकेव मातर्मैथिलीराक्षसीस्त्वयि तदैवार्द्रापराधास्त्वया रक्षन्त्यापवनात्मजाल्लघुतरा रामस्य गोष्ठीकृता काकं तं च विभीषणं शरणमित्युक्तिक्षमौ रक्षतः सा नः सान्द्रमहागसः सुखयतु क्षान्तिस्तवाकस्मिकी मातर्लक्ष्मी यथैव मैथिलजनस्तेनाध्वना ते वयं त्वद्दास्यैकरसाभिमानसुभगैर्भावैरिहामुत्र च जामाता दयितस्तवेति भवति सम्बन्धदृष्ट्या हरिं पश्येम प्रतियामयाम च परिचारान् प्रहृष्येम च पितेव त्वत्प्रेयान् जननि परिपूर्णागसि जने हितस्रोतो वृत्त्या भवति च कदाचित् कलुषधीः किमेतन्निर्दोषः क इह जगतीति त्वमुचितैः उपायैर्विस्मार्य स्वजनयसि माता तदसि नः नेतुर्नित्यसहायिनी जननि न स्त्रातुं त्वमत्रागता लोके त्वन्महिमावबोधबधिरे प्राप्ता विमर्दं बहु क्लिष्टं ग्रावसुमालती मृदुपदं विश्लिष्य वासो वने जातो धिक्करुणां दिगस्तु युवयोः स्वातन्त्र्यमत्यङ्कुशम् अधिशयितवानब्धिं नातो ममन्तबबन्धतं हरधनुरसौ वल्ली भञ्जं बभञ्ज च मैथिली अपि दशमुखीं लूत्वा रक्षकबन्धम् अनर्तयत् किमिव नपतिः कर्ता त्वच्चाटुचञ्चुमनोरथः दशशतपाणिपादवदनाक्षिमुखैरखिलैः अपि निजवैश्वरूप्यविभवैरनुरूपगुणैः अवतरणैर्रतैश्च रसयन् कमिता कमले क्वचन हि विभ्रमभ्रमिमुखे विनिमज्जति ते जननभवनप्रीत्या दुग्धार्णवं बहुमन्यसे जननि दयितप्रेम्णा पुष्णासि तत्परमं पदम् उदधि परमव्योम्नोर्विस्मृत्य मादृशरक्षणक्षममिति धिया भूयः श्रीरङ्गधामनि मोदसे औदार्यकारुणिकताश्रितवत्सलत्व पूर्वेषु सर्वमतिशायितमत्र मातः श्रीरङ्गधाम्नि यदुतान्यदुदाहरन्ति सीतावतारमुखमेतदमुष्य योग्या ऐश्वर्यमक्षरगतिं परमं पदं वा
कस्मैचिदञ्जलिभरं वहते वितीर्य अस्मै न किञ्चिदुचितं कृतमित्यथाम्ब त्वं लज्जसे कथय कोऽयमुदारभावः ज्ञानक्रियाभजनसम्पदकिञ्चनोऽहम् इच्छाधिकारशकनानुशयानभिज्ञः आगांसि देवि युवयोरपि दुःसहानि बध्नामि मूर्खचरितस्तव दुर्बरोऽसि इत्युक्तिकैतवशतेन विडम्बयामि तानम्ब सत्यवचसः पुरुषान् पुराणान् यद्वा न मे भुजबलं तव पादपद्म लाभे त्वमेव शरणं विदितकृतासि श्रीरङ्गे शरदशतं सहसुहृद्वर्गेण निष्कण्टकं निर्धुक्कं सुसुखं च दास्य रसिकां भुक्त्वा समृद्धिं परां युष्मत्पादसरोरुहान्तररजस्यामत्वमम्बा पिता सर्वं धर्ममपि त्वमेव भव नः स्वीकुर्वकस्मात् कृपाम्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीपराशरभट्टर तिरुवडिगळे शरणम्।